अथाष्टादशोऽध्यायः। मैत्रेय उवाच। इत्थं पृथुमभिष्टूय रुषा प्रस्फुरिताधरम् पुनराहावनिर्भीता संस्तभ्यात्मानमात्मना सन्नियच्छाभिवो मन्युं निबोधशावितं च मे सर्वतः सारमारत्ते यथा मधुकरो बुधः अस्मिल्लोकेऽथवामुष्मिन् मुनिभिस्तत्त्वदर्शिभिः दृष्टा योगः प्रयुक्ताश्च पुंसां श्रेयप्रसिद्धये तानातिष्ठति यः सम्यगुपायान् पूर्वदर्शितान् अवरश्रद्धयोपेत उपेयान् विन्दतेऽञ्जसा तान्नादृत्ययो विद्वानर्थानारभते स्वयं तस्य व्यभिचरन्त्यर्था आरब्धाश्च पुनः पुनः पुरा सृष्टा ह्योषधयो ब्रह्मणाया विशाम्पते पूज्यमाना मया दृष्टा असद्भिरृतव्रतैः अपालिता नादृता च भवद्भिर्लोकपालकैः चोरीभूतेऽथ लोकेऽहं यज्ञार्थेऽग्रसमोषधिः नूनं ताविरुदक्षिणा मयि कालेन भूयसा तत्र योगेन दृष्टेन भवानादातुमर्हति वत्सं कल्पय मे वीर येनाहं वत्सला तव दोक्ष्ये क्षीरमयान् कामान् अनुरूपं च दोहनं दुग्धारं च महाबाहो भूतानां भूतभावन अन्नमीप्सितमूर्जस्वद्भगवान् वाञ्छते यदि समां च कुरु मां राजन् देववृष्टं यथापयः अपरतावपि भद्रं ते उपावर्तेत मे विभो इति प्रियं हितं वाक्यं भुव आदाय भूपतिः वत्सं कृत्वा मनुं बाणावदुहत्सकलौषधिः तथा परे च सर्वत्र सारमाददते बुधः ततोऽन्ये च यथा कामं दुदुः पृथुभाविताम् ऋषयो दुदुहुर्देवीमिन्द्रियेष्वतसत्तम वत्सं बृहस्पतिं कृत्वा पयश्छन्दोमयं शुचि कृत्वा वत्सं सुरगणा इन्द्रं सोममदूदुहन् हिरण्मयेन पात्रेण वीर्यमोजो बलं पयः दैतेया दानवा वत्सं प्रह्लादमसुरर्षभम् विधाया दूदुहन् क्षीरमयपात्रे सुरासवम् गन्धर्वाप्सरसो दुक्षन् पात्रे पद्ममये पयः वत्सं विश्वावसुं कृत्वा गान्धर्वं मधुसौभगम् वत्सेन पितरोर्यम्णा कव्यं क्षीरमरुक्षत आमपात्रे महाभागः श्रद्धया श्राद्धदेवतः प्रकल्प्य वत्सं कपिलं सिद्धाः संकल्पनामयीं सिद्धिं नवस्य विद्यां च ये च विद्याधरादयः अन्ये च मायिनो मायामन्तर्धानाद्भुतात्मनां मयं प्रकल्प्यवत्सं ते
दुदुहुर्धारणामयीं यक्ष रक्षांसि भूतानि पिशाचः पिशिताशनः भूतेषु वत्सा दुदुहुः कपाले क्षतजासवम् तथा हयोदण्डशूकः सर्पा नागाश्च तक्षकम् विदाय वत्सं दुदुहुर्बिलपात्रे विषं पयः पशवो यवसं क्षीरं वत्सं कृत्वा च गोवृषम् अरण्यपात्रे चादुक्षन् मृगेन्द्रेण च दंष्ट्रिणः क्रव्यादः प्राणिनः क्रव्यं दुदुहुस्वे कलेवरे सुपर्णवत्सा विहगाश्चरं चाचरमेव च वटवत्सा वनस्पतयः पृथग्रसमयं पयः गिरयो हेमवद्वत्सा नानाधातुन् स्वसानुषु सर्वे स्वमुख्यवत्सेन स्वे स्वे पात्रे पृथक् पयः सर्वकामदुगां पृथ्वीं दुदुहुः पृथुभाविताम् एवं पृथ्वादयः पृथ्वीमन्नादः स्वन्नमात्मनः दोहवत्सादिभेदेन क्षीरभेदं कुरुद्वः ततो महीपतिप्रीतः सर्वकामदुगां पृथुः दुहितृत्वे चकारे मां प्रेम्णा दुहितृवत्सलः चूर्णयन् स्वधनुष्कोट्या गिरिकूटानि राजराट् भूमण्डलमिदं वैन्यः प्रायश्चक्रे समं विभुः अथास्मिन् भगवान् वैन्यः प्रजानां वृत्तिदः पिता निवासान् कल्पयाञ्चक्रे तत्र तत्र यथार्हतः ग्रामान् पुरपत्तनानि दुर्गाणि विविधानि च घोषान् व्रजान् सशिबिरानाकरान् हेटखर्वटान् प्राकृतोरिह नैवेषा पुरग्रामादिकल्पना यथा सुखं वसन्ति स्म तत्र तत्राकुतो भयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुविजये 18 अध्यायः।